ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुष्षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुष्षष्टितमे पाठे सर्वादौ अस्माभिः हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हलिति सूत्रस्थप्रत्युदाहरणविचाराः कृताः। तत्र अन्तिमं प्रत्युदाहरणविचारम् उपस्थापितवान् मूले ग्रन्थकारः यत् प्रथमहलग्रहणं किं राजा इति। तत्र प्रथमहलग्रहणं यदि न क्रियेत तर्हि राजा इत्यत्र न लोपः न स्यात्। तत्र उक्तमेव मूले न लोपादिर्न स्यात् इति। संयोगान्तलोपस्य असिद्धत्वात्, अर्थात् संयोगान्तस्य लोपः इत्यनेन यदि लोपः क्रियते तर्हि नकारलोपः अत्र न स्यात्। एवमेव अभिनोत्र इत्यादिषु तत्र अतोरोरप्लुतादप्लुते इत्यनेन उत्वमपि न स्यात् संयोगान्तलोपस्य असिद्धत्वात्। अतः अभिनोत्र राजा इत्यादीनि रूपाणि न सिद्ध्येयुः। अतः प्रथमहल्ग्रहणं कर्तव्यम् इति उक्तं। तस्मिन्नेव सन्दर्भे तत्रैव उक्तं यत् हल्ङ्यादिलोपस्तु असिद्धः न भवति, यतोहि सपादसप्ताध्याय्याम् इदं विधानं भवति। एवञ्च क्वचित् पुस्तकेषु तत्र दीर्घात् किम् इत्यतः आरभ्य एतत् प्रत्युदाहरणान्तः पाठः न दृश्यते, परन्तु अयं पाठः युज्यते एव, यतोहि प्रौढमनोरमा-ग्रन्थे एतत् सम्बद्धाः विचाराः कृताः वर्तन्ते इति। ततः सखा इति रूपं साधितं, सम्बोधने हे सखे इति साधितं। तत्र सम्बुद्धौ परतः अनङादेशः न भवति, अतः हरिवद्रूपमेव अत्र भवति हे सखे इति। तदनन्तरम् अस्माभिः तत्र द्वितीयाविभक्तेः, प्रथमाविभक्तेः द्विवचने बहुवचने, द्वितीयाविभक्तेः एकवचने द्विवचने च विशिष्टानां रूपाणां सखायौ सखायः सखायं सखायौ इत्यादीनां सिद्ध्यर्थं तत्र अचौण्यणिति इत्यनेन सखि इत्यत्र इकारस्य वृद्धिविधानं भवतु, तदर्थम् एतेषां प्रत्ययानां मणिदुपद्भावः भवतु इति एतदर्थं सख्युरसम्बुद्धौ इति सूत्रं पठितम् आदौ। तत्र सख्युरङ्गात् परं सम्बुद्धिवर्जं सर्वनामस्थानं मणिद्वत् स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। एवञ्च मणिद्वद्भावे सति तत्र अस्माभिः इदं रूपं साधितं। ततश्च तत्र नाम अणिद्वद्भावे सति अचुण्यणिति इत्यनेन सर्वत्रापि सर्वनामस्थानसंज्ञके प्रत्यये परतः वृद्धिः कृता सखिशब्दस्य। सखै इति सर्वत्रापि लब्धं। ततः तत्तत् प्रत्यये परतः ऐकारस्य आयादेशे सति सखायौ सखायः सखायं सखायौ इत्यादीनि रूपाणि साधितानि। वृद्धिस्तु अचुण्यणिति इत्यनेन सूत्रेण कृता। तस्य च सूत्रस्य ञिदिणिति च परे अजन्ताङ्गस्य वृद्धिः स्यात् इति अर्थः अस्माभिः दृष्टः। तदनन्तरं तत्र सखिशब्दस्य घिसंज्ञा न भवति इति कृत्वा तत्र घिसंज्ञाभावात् तत्कार्यमपि न भवति, अर्थात् तृतीयाविभक्तेः एकवचने आङ्गोनास्त्रियाम् इति न प्रवर्तते, सामान्येन यण एव प्रवर्तते, सख्या इति सिद्धं भवति। द्विवचने बहुवचने हरिवद्रूपाणि, चतुर्थीविभक्तेः एकवचने अपि यणि सति सख्ये इति रूपं भवति, न तु तत्र गुणः न भवति। अन्यथा घेर्ङिति इत्यनेन गुणे सति पुनः अयादेशे सखये इति हरये इति वत् स्यात्, तत्तु अनिष्टं नापेक्षितम्।
तत्र चतुर्थीविभक्तेः द्विवचने बहुवचने च हरिवद्रूपाणि भवन्ति इत्युक्तमेव। तदनन्तरं पञ्चमीविभक्तेः एकवचने षष्ठीविभक्तेः च एकवचने विशेषः कश्चन भवति। तन्नाम तत्र यणादेशात् परं सख्यस् इति या स्थितिः लब्धा भवति, तत्र मध्ये यः अकारः भवति, नसिंहसोः यः अकारः भवति, तस्य उदादेशविधायकं सूत्रम् अस्माभिः आरब्धं वर्तते। ख्यत्यात् परस्य, तत्र प्रकृतसूत्रे ख्यत्यात् इत्यनेन किम् अवगन्तव्यम् चेत् खि खी ति ति इत्यनयोः कृतयणादेशयोः अयं निर्देशः, एतन्निर्देशद्वयं भवति ख्यात्य इति अस्माभिः तत्र पठितं। तदनन्तरं प्रकृतसूत्रं प्रति अति इत्यनुवर्तते। ततश्च ऋतुः इत्यतः उदित्यनुवर्तते। एकः पूर्वपरयोः इत्यस्य तु अत्र निवृत्तिः जायते इति पठितं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। ततश्च ङसिङसोः अवयवस्य अतः इति लभ्यते। ऋतुः इत्यतः उदित्यनुवर्तते। एकः पूर्वपरयोः इति तु निवृत्तम् इति एतावान् विषयः अस्माभिः गते पाठे पठितः आसीत्। ख्यत्यात् परस्य इति सूत्रस्य विचारः अस्माभिः क्रियमाणः वर्तते। अतः तत्र अग्रे अस्य सूत्रार्थं प्रतिगन्तुं व्याख्याता किं कथयन्नस्ति तद् द्रष्टव्यं वर्तते। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्य अस्य पञ्चषष्टितमः पाठः अथवा पञ्चषष्ठः पाठः अधुना आरब्धो भवति। व्याख्याता किं कथयति पश्यन्तु। परग्रहणसामर्थ्यात् अस्याः पङ्क्तेः गतपङ्क्त्या सम्बन्धः वर्तते। किं गतपङ्क्तिः का आसीत्? एकः पूर्वपरयोः इति तु निवृत्तं, एकः पूर्वपरयोः इत्यस्य अत्र सम्बन्धः नास्ति। अस्य अधिकारः, अयमधिकारः अत्र न प्रवर्तते, सः तु निवृत्तः। कुतः? परग्रहणसामर्थ्यात्, ख्यत्यात् परस्य इत्युक्तं खलु। कस्य कार्यं भवेत्? परस्य एव भवेत् इत्युच्यते। तर्हि विशेषग्रहणसामर्थ्यात् एकः पूर्वपरयोः इत्यस्य अत्र प्रसङ्गः नास्ति इति कथयति। अन्यथा ख्यत्यात् इत्यादि अन्यथा ख्यत्यात् इति पञ्चमीनिर्देशादेव सिद्धे किं तेन, एवं खलु। यदि एकः पूर्वपरयोः इति अत्र अपेक्षितः एव स्यात् तर्हि प्रकृते परस्य इत्यस्य ग्रहणं न कुर्यात्। अपि च परस्य इति यः अर्थः लब्धः अत्र वर्तते, परस्य इत्यनेन यद्विवक्षितं वर्तते तत्तु केवलेन ख्यत्यात् इति पञ्चम्यन्तेन पदेन एव खलु प्राप्तुं शक्यते स्म, वा न वा? केवलेन ख्यत्यात् इति पदेनैव तस्य सिद्धिः भवितुमर्हति स्म। एवं किल। यतः तत्र दिग्योगपञ्चमी इति कृत्वा तदेव तत्र तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थित्य अयमर्थः लभ्यते स्म खलु। अतः परस्य इति ग्रहणं यत् कृतं वर्तते तदत्र ज्ञापकं भवति। यत् एकः पूर्वपरयोः इत्ययम् अधिकारः अत्र नैव सम्बध्यते इति। समीचीनं। तदाह नाम एतावत् सर्वं मनसि कृत्य ततः सूत्रार्थं कथयति। किं कथयति तत् पश्यामः। तत्र खितिशब्दाभ्याम् इत्यादिना इति मूले पश्यामः। खितिशब्दाभ्यां, खी इति शब्दाभ्यां
एवं खलु। कृतयणादेशाभ्यां नाम यणादेशः जातः स्यात्, समीचीनं। परस्य नाम एतादृशाभ्यां शब्दाभ्यां परस्य ङसि ङसोः अतः उत्स्यात् नाम ङस् ङस् ङसि इत्यस्य यः अकारः, ङस् इत्यस्य च यः अकारः, तस्य अकारस्य स्थाने उदादेशो भवति इत्यर्थः। एवं खलु। उदाह्रियते सख्युः मूले इति तत्र व्याख्याता कथयति। सख्युरिति कथयति सख्यस् इति स्थिते यकारात् अकारस्य एवं खलु। का स्थितिः आसीत्? सखी अस् षष्ठीविभक्तेः एकवचने अपि एवमेव। अत्र खि इति अस्ति, तस्य इकारस्य यणादेशः जातः कृतः वर्तते, अतः सख्यस् इति लब्धं वर्तते। तत्र च यः अकारः वर्तते ङसि अथवा ङस् इत्यस्य, उभयत्र चिन्तनीयं। तत्र यकारात् परतः यः अकारः वर्तते सः प्रत्ययावयवः ङसि इत्यस्य अकारः, अपि च षष्ठीविभक्तेः एकवचने ङस् इत्यस्य अकारः। ङकारस्तु तत्र न भवति, तस्य इतिसंज्ञत्वात् लोपः भवति। सम्यक् कथयति इति स्थिते यकारात् अकारस्य उकारे एवं खलु। यकारात् यः अकारः वर्तते तस्य उकारे, केन उकारः? ख्यत्यात् परस्य इत्यनेन उदादेशः इत्युक्तं खलु। उकारे का स्थितिः जाता? उस् सख्युस् इति स्थितिः जाता। कथयति ऋत्वविसर्गौ एवं खलु। तत्र यः सख्युस् इति स्थितौ सकारः वर्तते, तस्य सकारस्य ऋत्वं सजुषोरुः इत्यनेन विसर्गश्च खरवसानयोः विसर्जनीयः। किं सिद्ध्यति? सख्युः इति सिद्ध्यति। सम्यक्। इति पञ्चमी विभक्तेः एकवचने। द्विवचने सखिभ्यां यथा चतुर्थी द्विवचने साधितं तद्वत्, अथवा हरिभ्याम् इति वत्। बहुवचने सखिभ्यः हरिभ्यः इति वत्। समीचीनम्। इदानीं षष्ठीविभक्तेः एकवचने सख्युः एवमेव साधनीयः प्रयोगः। परतः ङसि न, परन्तु ङस् इति प्रत्ययः भवति। एतावानेव भेदः। अग्रे कथयति एवमेव। अग्रे तु साक्षात् सप्तमीं प्रति गतः, परन्तु वयं षष्ठीविभक्तेः द्विवचनस्य अपि अत्र चिन्तनं कुर्मः। सखिशब्दात् तत्र षष्ठीद्विवचने ओस् इति प्रत्ययः, तत्र विशेषः नास्ति इति कृत्वा एषः अधिकं नोक्तवान्। तर्हि तत्र सखि ओस् इत्यवस्थायां केवलः यण् एवं किल। सख्य ओस् सख्योस् सस्य ऋत्वविसर्गे सति हर्योः इति वत् सख्योः इति रूपं सिद्धं भवति। बहुवचने सखीनां हरीणाम् इति यथा साध्यते तद्वत् सखीनाम् अत्रापि ह्रस्वनद्यापो नुट् इत्यनेन नुट् भवति। नुटि सति सखीनां, ततः नाम इत्यनेन दीर्घो भवति। सखीनां हरीणाम् इति वत् सखीनाम् इत्यपि रूपं सिद्धं भवति। सप्तमी विभक्तेः एकवचनस्य अस्ति अधुना प्रसङ्गः। हरिशब्दस्य तु हरौ इति प्रयोगः भवति, परन्तु अत्र तु सखौ इति न सख्यौ इति रूपं साधनीयं वर्तते। तत्रैव व्याख्याता कथयति, पश्यन्तु। ङौ अर्थात् ङि इति प्रत्ययः यदा परतः भवति तदा सखि इति स्थिते, सखि इत्यत्र यः वर्तते इकारः, ततः च परतः इ इति कः इकारः, द्वितीयः यः इकारः दृश्यते सः कः? सः प्रत्ययस्य
सः प्रत्ययः सप्तमीविभक्तेः एकवचनस्थः प्रत्ययः कथयति इति स्थिते घित्वा भावात् सखिशब्दस्य घिसंज्ञा तु न भवत्येव एवं खलु घित्वा भावात् अच्छघेः इत्यस्य अप्रवृत्त्या एवं खलु नाम घि अस्य न वर्तते अतः अच्छघेः इत्यनेन तत्र ङी स्थाने औ इति कर्तुं न शक्यते एवं खलु वस्तुतः तेन एकमेव कार्यं न क्रियते तेन तु इकारान्तस्य अकारादेशः अपि क्रियते अदादेशोऽपि क्रियते परन्तु प्रकृते तु घिसंज्ञा एव नास्ति तर्हि तस्य औकारादेशः अपि भवितुं नार्हति सखि इत्यत्र विद्यमानस्य इकारस्य घिसंज्ञा नास्ति अच्छघेः इत्यस्य कृते घिसंज्ञकः एव शब्दः अपेक्षितः भवति एवं खलु ततः कथयति अच्छघेः इत्यस्य अप्रवृत्त्या सवर्णदीर्घे प्राप्ते तर्हि अच्छघेः इति यदि न स्यात् तर्हि सवर्णदीर्घः प्राप्यमाणः अस्ति परन्तु सवर्णदीर्घः यदि स्यात् तर्हि सखी इति अनिष्टं रूपं स्यात् सप्तमीविभक्तेः एकवचने इदमनिष्टं रूपं तु प्रकृते नापेक्षितम् इति कृत्वा तत्र उच्यते नाम सवर्णदीर्घः प्राप्तः अस्ति परन्तु प्राप्तौ सत्यामेव तत्र उच्यते किम् औत् एवं किल तत्र कथयति इदुद्भ्याम् इति सूत्रमनुवर्तते एवं खलु औत् इति सूत्रं वर्तते तस्मिन् सूत्रे एकमेव पदं भवति प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति एवं किल कथयति इति सूत्रमनुवर्तते अग्रे कथयति ङेराम् इत्यतः ङेरिति च ङेरां नद्यां मुनिभ्यः वयं पश्यन्तः स्मः सप्तमाध्यायस्य तृतीयपादस्य अष्टोत्तरशततमं सूत्रमिदं भवति सम्यक् कथयति ङेराम् इत्यतः ङेरिति नाम ततः ङेः इत्यपि अनुवर्तते तदाह इदुद्भ्याम् इत्यादिना एवं खलु तत्र मूले पश्यन्तु इदुद्भ्यां परस्य ङेः औत् स्यात् इति इत् तत्र इदुद्भ्याम् इति सूत्रम् अनुवर्तते इत्युक्तमेव ङेरां नद्यामुनिभ्यः इत्यतः ङेः इत्यनुवर्तते सूत्रार्थः इदुद्भ्याम् इत् इत्यनेन कः ग्राह्यः इकारः ह्रस्व इकारः उत् इत्यनेन कः ग्राह्यः उकारः ह्रस्वः उकारः कथयति इदुद्भ्यां परस्य ङेः औत् स्यात् नाम ङि इति यः प्रत्ययः तस्य स्थाने औदादेशो भवति इत्यर्थः एवं खलु इति सूत्रार्थः व्याख्याता कथयति ननु घिसंज्ञकेषु हरिकव्यादिषु अच्छघेः इति प्रवर्तते एवं खलु हरिकवि इत्यादिषु येषां घिसंज्ञा भवति शेषोघ्यसखी इत्यनेन तत्र अच्छघेः इत्यस्य प्रवृत्तिः भवति इति प्रवर्तते कथयति नदीसंज्ञकेषु तु इदुद्भ्यामिति पूर्वसूत्रं प्रवर्तते एवं खलु नदीसंज्ञकाः सन्ति ये शब्दाः तत्र इदुद्भ्याम् इत्यस्य सूत्रस्य प्रवृत्तिः भवति अतः सूत्रद्वयविषयात् अन्यौ सखिपतिशब्दौ एव अस्य सूत्रस्य विषयौ इति वक्तव्यम् इति व्यक्तम् इति स्पष्टं भवति इति ज्ञातं भवति अर्थं किं पुनः पश्यन्तु अतः सूत्रद्वयविषयात् अन्यौ सूत्रद्वयं किम् अच्छघेः इति इदुद्भ्याम् इति च इति इदुद्भ्याम् इति यद्यपि अग्रे पठिष्यते तावता न पठितं वर्तते एवं खलु कथयति अतः सूत्रद्वयविषयात् अन्यौ सखिपतिशब्दौ सूत्रद्वयविषयादन्यौ नाम सूत्रद्वयस्य विषयभूतौ एतौ शब्दौ न भवतः कौ सखिशब्दः प्रतिशब्दः च
कथयति सखिपतिशब्दौ एव अस्य सूत्रस्य विषयौ कस्य औत् इति इत्यस्य सूत्रस्य विषयौ इति व्यक्तम् इति ज्ञायते। सम्यक् कथयति एवञ्च उकारानुवृत्तिर्व्यर्था इत्यत आह इति। नाम प्रकृते अस्य उदाहरणस्य अस्य सूत्रस्य उकारान्तः शब्दः उदाहरणमेव न सम्भवति भोः इति स्पष्टतया अत्र ज्ञायमानम् अस्ति किल वा न वा? तर्हि कुतः अत्र उतः अपि अनुवर्तनम् आनेयम्? इदुभ्यामिति कुतः वक्तव्यम्? इतः परस्य ङेरौत् स्यात् इति वक्तव्यम्। उतः इति कुतः उच्यते? उकारान्तः शब्दः अस्य उदाहरणमेव न सम्भवति वा न वा? तर्हि सूत्रार्थे उद्ग्रहणं कुतः? इदुद्भ्याम् इत्यत्र उद्ग्रहणं कुतः? तदेव कथयति। एवञ्च उकारानुवृत्तिर्व्यर्था, नाम उकारस्य अनुवृत्तिः अत्र इदुद्भ्याम् इत्यस्मात् सूत्रात् अत्र नाम औत् इति सूत्रं प्रति व्यर्था एव इत्यतः अतः कथयति। किं कथयति? उकारेति मूले पश्यन्तु, उकारानुवृत्तिरुत्तरार्था, नाम एषा अनुवृत्तिः, उकारस्य अनुवृत्तिः उत्तरार्थः वर्तते। नाम उत्तरे नाम अग्रे यत् सूत्रं वर्तते तस्य कृते एषा अनुवृत्तिः अपेक्षिता। कथयति व्याख्या तत्र स्पष्टं करोति। उकारानुवृत्तिः अच्चघेः इति सूत्रे अनुवृत्त्यर्थे इत्यर्थः, अनुवृत्त्यर्था इत्यर्थः। एवं खलु? अच्चघेः इत्यत्र भवन्तः पश्यन्तु सूत्रार्थम्। इदुद्भ्याम् उत्तरस्य ङेः औत् स्यात् घेः अन्तादेशश्चाकारः इत्युच्यते। यतः तत्र हरि इत्यस्मात् ङि प्रत्यये परतः हरौ इत्येव न साधनीयम्। अस्माभिः गुरु इत्यस्मात् ङि परतः गुरौ इत्यपि साधयिष्यते अग्रे उकारान्तेषु। अतः तत्र उकारानुवृत्तिः अपेक्षिता, अर्थात् उत् इत्यस्य अपेक्षा तत्र वर्तते। अतः तत्र अनुवृत्तिः एषा गता भवतु इति एतदर्थम् अत्रापि तस्मात् सूत्रात् उत् इत्यस्य अनुवर्तनं स्वीक्रियते। यदि अत्र न स्वीकृतं स्यात् तर्हि अनुवृत्तौ बाधः स्यात्, बाधया च उत्तरसूत्रं प्रति तस्याः आगमनं न स्यात् इति एतत् कृत्वा स्पष्टतार्थम् अत्रापि इदुभ्याम् इति उच्यते इति भावः। समीचीनम् इति स्पष्टतार्थमुक्तम्। अस्य च अपेक्षा गुरौ इत्यादिरूपसाधनवेलायां भविष्यति। अग्रे कथयति सख्यौ इति ङेः औत्वे यणि रूपमिति भावः। अर्थात् सखि इत्यस्मात् शब्दात् ङि प्रत्ययः परतः भवति। अतः सखि इत्यत्र यः इकारः अस्ति तस्य नैव, सखि इत्यस्मात् परतः यः ङि अस्ति तस्य औत्वं भवति, औत् इति भवति। केन सूत्रेण? औत् इत्यनेन। औत् अर्थात् औ इति वर्णः तत्र आगच्छति इति। अतः सखि औ। तदनन्तरं यणिरूपम् इति उक्तवान् व्याख्या। यण् भवति, इको यणच् इत्यनेन सखि इत्यत्र इकारस्य स्थाने यकारः भवति। सख्य औ, सख्यौ इति रूपं तत्र भवति सिद्धम्। सम्यक्। अग्रे कथयति शेषं हरिवत्। शेषं किमवशिष्टं? रूपद्वयमेव खलु अवशिष्टं। सप्तमीविभक्तेः द्विवचने हर्योः इतिवत् सख्योः, बहुवचने तत्र यथा हरिषु तद्वद् सखिषु रीत्या रूपं भवति। सम्यक्। एवञ्च सखिशब्दस्य रूपाणि इमानि: सखा सखायौ, सखायः सखायं, सखायौ सखीन्,
सख्या सखिभ्यां सखिभिः सख्ये सखिभ्यां सखिभ्यः सख्युः सखिभ्यां सखिभ्यः सख्युः सखीनां सख्यौ सख्योः सखीषु किञ्च सम्बोधने अपि हे सखे इति रूपम् अस्माभिः साधितम्। इदानीं सखिशब्दसम्बद्धाः एव केचन विशेषाः अग्रे वर्तन्ते उच्यमानाः। तद्विशेषबलेन अस्माभिः अन्याः अपि व्यवस्थाः काश्चन ज्ञास्यन्ते। समीचीनम्। तत्र अग्रे कथयति व्याख्याता, पश्यन्तु। सुसखेति मूले पश्यन्तु। शोभनः सखा सुसखा कथयति प्रादिसमासः। अग्रे समासेषु वयं पठिष्यामः। तत्र कुगतिप्रादयः इत्यनेन प्रादिसमासो भवति। तत्र सु इति प्रादिषु पठ्यते इति कृत्वा प्रादिसमासः अत्र कुगतिप्रादयः इत्यनेन उच्यते। शोभनार्थे सु इति उपयुज्यते। तस्य सु इत्यस्य सखि इति शब्देन सह समासः भवति। सुसखि इति मूलशब्दः अत्र सिद्धो भवति। तस्य प्रथमाविभक्तेः एकवचने यथा अस्माभिः सखा इति रूपं साधितं सख्युरसम्बुद्धौ नैव अनङ्सौ एवं खलु सख्युरसम्बुद्धौ इत्यादीनां सूत्राणां प्रवृत्त्या अचोण्यणिति हल्ङ्याभ्यो दीर्घात् सुतिसुरुतं हल् इत्यादिना सर्वं न लोपः प्रातिपदिकान्तस्य इत्यादि यथा इत्येवं रीत्या यथा तत्र सखा इत्यस्य सिद्धिः कृता, तद्वत् सुसखी इत्यस्य इति सखिशब्दान्तस्यापि सुसखा इति रूपं भवति। सखिशब्दः तस्य प्रथमाविभक्तेः एकवचने सखा, सुसखिशब्दः सख्यन्तः तस्यापि प्रथमाविभक्तेः एकवचने सखा इति अन्ते श्रूयते। आहत्य पदं तत्र भवति सुसखा इति। तच्च मूले निष्पन्नं तत्र समासविषयमात्रम् उक्त्वा कथितं किं शोभनः सखा सुसखा इति। समीचीनम्। अग्रे कथयति राजाः सखिभ्यश्टच् इति टच् तु न भवति। एतेन सूत्रेण समासान्तः टच् प्रत्ययः तु न भवति। अग्रे पठिष्यते अस्माभिः इदं। यदि समासान्तः टच् अत्र यदि स्यात् तर्हि सुसखी इति रूपं न स्यात्, टचः अवशिष्यते। सखी इत्यत्र इकारस्य यस्य इत्यनेन लोपः भवति। सुसख सुसखा इति अकारान्तशब्दः स्यात्, परन्तु प्रकृते सः समासान्तः टजेव न भवति। कुतः? न पूजनात् इति निषेधात् समासान्तस्य निषेधः उच्यते। न पूजनात् पूजावाचकः यदि शब्दः अथवा पूजार्थे गम्यमाने समासान्तः टच् प्रत्ययः न भवति। पूजा नाम सम्माननम्, एवं खलु। अतः अनेन निषेधेन तत्र सुसखी इति इकारान्तः एव शब्दः भवति। समासान्तः टच् प्रत्ययः अत्र न भवति। समीचीनम्। अग्रे कथयति अनङ्सौ उपधादीर्घः। अनङ्सौ इत्यनेन तदेव सुसखी सु इत्यस्याम् अवस्थायाम् अनङादेशः भवति इकारस्य स्थाने। समीचीनम्। उपधादीर्घः केन? सर्वनामस्थाने च सम्बुद्धौ का स्थितिः जायते? सुसखान् स हल्ङ्यादिलोपः नाम स इत्यस्य लोपः। सुसखान् न लोपः, अर्थात् न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः इति नकारलोपिति भावः। नाम सुसखा इति प्रयोगस्य सिद्धिं कृतवान्।
पूर्वमपि उक्तं यथा सखा शब्दः सिद्ध्यति तत्र यथा प्रक्रिया वर्तते सैव प्रक्रिया सुसखी इति शब्दस्यापि वर्तते। समीचीनं। शोभनः सखा सुसखा इत्यत्र तदेव प्रादिसमासः भवति इति च अस्माभिः पठितम्। ततः सुसखायौ सुसखायः यथा तत्र द्विवचने सखायौ इति रूपं पठितं तद्वत् सुसखी शब्दस्य सुसखायौ अर्थात् अन्या प्रक्रिया अत्र एवं तद्वदेव भविष्यति। सख्युरसम्बुद्धौ इत्यनेन णिद्वद्भावः बहुवचने अपि सुसखायः यथा सखायः तद्वत् सुसखी इत्यस्मात् सुसखायः इत्यपि प्रयोगः भवति इत्यर्थः। अग्रे कथयति णिद्वद्भावः वृद्धिः। णिद्वद्भावः नाम तदेव सख्युरसम्बुद्धौ इत्यनेन सूत्रेण णिद्वद्भावः भवति सर्वनामस्थानप्रत्यये परतः सखिशब्दस्य। आयादेश इति भावः तर्हि उभयत्रापि उभयत्र नाम द्विवचने बहुवचने चापि तत्र आयादेशो भवति। इकारस्य स्थाने ऐ इति भवति तस्य आयादेशः भवति। सुसखायौ सुसखायः इति रूपद्वयं यथा पूर्वं सिद्ध्यति। केवलः भेदः एषः तत्र सखी इति मूलशब्दः प्रकृते तु सुसखी इति मूलशब्दः वर्तते। समीचीनम्। अग्रे कथयति ननु अनङ्णित्वे अनङ् अर्थात् केन सूत्रेण अनङ्सौ णित्वम् अर्थात् णित्वं केन सूत्रेण सख्युरसम्बुद्धौ इत्यनेन। सम्यक् कथयति अनङ्णिद्वत्वे अर्थात् अनङादेशे णिद्वद्भावे च सति नैव सति इति न नाम अनङादेशः यः वर्तते णिद्वद्भावश्च यः वर्तते एतद्द्वयम् अनङ्णिद्वत्वे सखिशब्दस्य विधीयमाने नाम अनङादेशः सखिशब्दस्य उच्यते तस्य अन्त्यस्य इकारस्य उच्यते। णिद्वद्भावः अपि सखीशब्दात् परतः विद्यमानस्य उच्यते एवं खलु सर्वनामस्थानस्य। कथयति सखिशब्दस्य विधीयमाने कथं सुसखिशब्दे स्याताम् एवं खलु सखिशब्दः सखिशब्दः सुसखिशब्दः न सखिशब्दः सुसखिशब्दस्तु सखिशब्दभिन्नः। तर्हि अनङादेशः णिद्वद्भावस्तु णिद्वद्भावश्च तु सखिशब्दस्य एव उक्तः। अनङादेशः सखिशब्दस्य णिद्वद्भावः सखिशब्दात् परतः विद्यमानस्य उक्तः न तु सुसखिशब्दस्य अनङादेशः उक्तः न च सुसखिशब्दात् परतः सर्वनामस्थानस्य णिद्वद्भावः उक्तः। अतः आक्षिप्यते पूर्वपक्षिणा आक्षेपः अत्र क्रियते कथं सुसखिशब्दे स्याताम् अनङ्णिद्वद्भावौ इति भावः। कथयति इत्यत आह समाधानं कथयति भवति भोः इति कथयति तत्र समाधानं कथयति अनङ् इत्यादि मूले पश्यन्तु पङ्क्तिः अस्ति अनङ्णिद्वद्भावयोः आङ्गत्वात् तदन्तेऽपि प्रवृत्तिः इति एवं किल नाम अनङ्णिद्वद्भावयोः प्रकृते आङ्गत्वात् नाम अङ्गाधिकारे अस्ति इदम् उभयमपि आङ्गत्वात् अर्थात् अङ्गस्य इदम् आङ्गम् अङ्गाधिकारे इदं वर्तते अथवा अङ्गे भवम् आङ्गं किं सख्युरसम्बुद्धौ इत्यपि अनङ्सौ इत्यपि। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य सप्तमाध्यायस्य समाप्तिं यावत् अङ्गाधिकारो भवति इति च अस्माभिः अङ्गस्य इति सूत्रपठनवेलायां श्रुतमेव। एवं खलु कथयति तदन्तेऽपि प्रवृत्तिः कुतः तत्र एका परिभाषा अपि अस्माभिः पठिता पूर्वं व्याख्यायां किं जरायाः जरसंज्ञातरस्याम् इत्यत्र तु मूले एव पठिता एवं खलु
कथयति अङ्गाधिकारस्थतया पदाङ्गाधिकारे परिभाषा कथं पदाङ्गाधिकारे तस्य च तदन्तस्य च एवं खलु इति परिभाषया सखिशब्दान्तेऽपि प्रवृत्तिरित्यर्थः एवं खलु तत्र मूले अर्थः मूले या पङ्क्तिः उक्ता अनङ्निद्वद्भावयोः आङ्गत्वात् तदन्ते प्रवृत्तिः इत्यत्र एवं किल तस्य अयमर्थः वर्तते नाम अनङ्विधानम् अणिद्वद्भावविधानं च इत्येतदुभयम् अङ्गाधिकारे पठितं तत्र च तदेव पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषायाः उपस्थित्याः अनङ्निद्वद्भावौ इमौ न केवलौ तत्र सखिशब्दविषयौ परन्तु सुसखिशब्दविषयौ अपि अर्थात् सुसखि इति शब्दसन्दर्भे अपि प्रवर्तेते इति भावः समीचीनम् अग्रे कथयति मन्ये एषा पङ्क्तिः स्पष्टा स्यात् भवताम् तर्हि एतेन किम् एतावता किम् आयातम् एतावता तदेव सर्वनामस्थानप्रत्यये परतः तस्य सखिशब्दात् सर्वनामस्थानप्रत्यये परतः तस्य सर्वनामस्थानप्रत्ययस्य णिद्वद्भावः भवति तस्य णित्वे सति च अचौण्यणिति इत्यनेन वृद्धिः भविष्यति यतः सखिशब्दस्य चतुर्षु प्रत्ययेषु परतः औ शस् अम् औट् अस्माभिः वृद्धियुक्तानि रूपाणि साधितानि तद्वद् अत्रापि ज्ञेयानि अर्थात् तदेव सुसखा सुसखायौ सुसखायः सुसखायं सुसखायौ इति एतावन्ति रूपाणि एतावता अस्माभिः साधितानि वर्तन्ते सम्यक् प्रथमपुरुषस्य एकवचने तु सर्वनामस्थानसंज्ञके प्रत्यये परतः सत्यपि वृद्धिः न भवति कुतः तत्र अनादेशः यः भवति सः वृद्धेः अपेक्षया अथवा वृद्धिं प्रबाध्य अथवा णिद्वद्भावं प्रबाध्य प्रवर्तयति ज्ञेयं सम्यक् अतः णिद्वद्भावस्य फलं तु प्रथमाद्विवचने बहुवचने द्वितीया एकवचने द्विवचने च ज्ञेयम् सम्यक् अग्रे पुनः कश्चन विचारः आरब्धः कथयति नन्वेवं सति सुसखि शब्दे असखि इति पर्युदासात् घित्वा भावे नात्वादिन स्यात् इत्यत आह इति इदानीं तृतीयाविभक्तेः एकवचने अस्माभिः रूपं साधनीयं वर्तते सुसखिना एवं खलु तर्हि तत्र आक्षिप्यमाणं वर्तते पूर्वपक्षिणा किं कथयति सः नन्वेवं सति सुसखिशब्दे असखीति पर्युदासात् नाम सुसखी इति यः शब्दः तस्मिन् तत्र असखीति पर्युदासात् अर्थात् शेषोऽघ्यसखी शेषः घि असखी इत्युक्तं खलु तच्च सूत्रम् अङ्गाधिकारस्थं नास्ति इति स्मरन्तु तत्तु सूत्रं प्रथमाध्यायस्थं वर्तते चतुर्थे पादे वा न वा शेषोऽघ्यसखी इति तत्रत्यं तत्सूत्रं वर्तते प्रथमाध्यायस्य चतुर्थपादस्य सप्तमं सूत्रं कथयति तद् कथयति सुसखी शब्दे असखी इति पर्युदासात् नाम सूत्रे तत्र शेषः घि असखी नाम सखीशब्दस्य घिसंज्ञा न भवति इति कथयति घित्वा भावे नाम घिसंज्ञायाः तु अभावः भवति घिसंज्ञा न भवति कथयति नात्वादि तस्य न स्यात् अर्थात् टास् तत्र टा इत्यस्य स्थाने आमोनास्त्रियाम् इत्यनेन सूत्रेण नात्वम् अर्थात् न इति आदेशः न स्यात् इत्यत आह अतः कथयति किं कथयति समुदायस्येति इति मूले पश्यन्तु समुदायस्य सखिरूपत्वाभावात् समुदायः यः वर्तते सुसखी
एवं खलु। तस्य सुसखी इति यः समुदायः वर्तते, रसमासः यः वर्तते, सः सखीरूपत्वं न भजते। तस्य एकदेशः एव सखीरूपत्वं भजते। समग्रः समुदायः सखीरूपत्वं न भजते। सुसखी न सखी। यः सखी सः सुसखी इत्यस्य एकदेशः वा न वा? कथं मूले पश्यन्तु। समुदायस्य सखीरूपत्वाभावात् असखी इति निषेधः अप्रवृत्तेर्घिसंज्ञा। नाम सखीशब्दस्यैव घीसंज्ञायाः निषेधः उच्यते। प्रकृते तु सुसखी इति समुदायः वर्तते वा न वा? प्रकृते तु सुसखी इति समुदायः वर्तते। समुदायः च यः वर्तते सुसखी, तस्य निषेधः शेषोऽघ्यसखी इत्यत्र नास्ति। तत्र तु सखीशब्दस्य एव घीसंज्ञायाः निषेधो वर्तते। सम्यक्। तेन किम् आयातं? तेन सुसखी इत्यस्य घीसंज्ञा भवत्येव यदि तर्हि तदाश्रितं कार्यम् आङ्गोना स्त्रियाम् इति सुसखी इति शब्दात् परतः टा इत्यस्य न इति आदेशोऽपि भविष्यत्येव। कथयति व्याख्याता कथयति अग्रे। न च सुसखीशब्दस्य सखीशब्दरूपत्वाभावे अपि। एवं खलु। नाम सुसखी इति शब्दः यः वर्तते तस्य सुसखी शब्दरूपत्वं नास्ति। सुसखी सखीशब्दरूपत्वस्य अभावे अपि कस्य सुसखी इति शब्दस्य कथयति सखीशब्दान्तत्वात्। किं तेन सखीशब्दान्तत्तं तु खलु वर्तते एव सुसखीशब्दस्य। कथयति सखीशब्दान्तत्वात् असखी इति परिदासः अपि। नाम असखी इति यः निषेधः वर्तते, असखी इति परिदासः अपि दुर्निर्वार इति वाच्यम्। नाम असखी नाम तत्र क्व शेषोऽघ्यसखी इत्यत्र असखी इति परिदासः नाम प्रतिषेधः निषेधः यः उक्तः वर्तते सः दुर्निर्वारः। नाम वारयितुं न शक्यते, निवारयितुं न शक्यते। अर्थात् सः परिदासः अत्र प्रवर्त्स्यति एव। तेन अत्र घिसंज्ञायाः निषेधः भविष्यत्येव सुसखीशब्दस्य इति वाच्यम् इति न वक्तव्यम् इति भवता न वक्तव्यं। केन? पूर्वपक्षिणा। कुतः न वक्तव्यं? कथयति शेषोऽघ्यसखी इत्यस्य पदाङ्गाधिकारस्थत्वाभावादिति भावः। भोः, अनङ्नित्वद्भावौ साधितौ कुतः? यतोहि अनङ् इति विधानं मणिद्वद्भावविधानं च अङ्गाधिकारस्थं वर्तते। परन्तु सखीशब्दस्य घिसंज्ञायाः निषेधस्तु शेषोऽघ्यसखी इति न पदाङ्गाधिकारस्थत्वं। पदाधिकारे अपि नान्तर्भवति, अङ्गाधिकारेऽपि नान्तर्भवति वा न वा? तत्तु प्रथमाध्यायस्य विषयः। सः तु प्रथमाध्यायस्य विषयः। अतः केवलस्य सखीशब्दस्य एव घिसंज्ञायाः निषेधः वक्तुं युक्तः। सुसखीशब्दस्य तु घिसंज्ञायाः निषेधः वक्तुम् अयुक्तः। अतः प्रकृते घिसंज्ञा भवत्येव इति भावः। तदेव महोदय उक्तं समुदायस्य सखीरूपत्वाभावात् असखी इति निषेधः अप्रवृत्तेर्घिसंज्ञा। नाम असखी नाम शेषोऽघ्यसखी इत्यस्य निषेधस्य प्रवृत्तिर्न भवति इति कृत्वा घिसंज्ञा भवत्येव। घिसंज्ञा भवति यदि तर्हि आङ्गोना स्त्रियाम् इति प्रवर्तते एव खलु। तदेव कथयति अग्रे मूले व्याख्यायां कथयति। किं कथयति? सुसखिनेति घित्वान्नात्वे रूपं। नाम सुसखिना इत्यत्र सुसखी इत्यस्य घिसंज्ञा भवत्येव तत्र निषेधः न प्रवर्तते। सः निषेधस्तु सखीशब्दविषय एव उच्यते। अतः प्रकृते आङ्गोना स्त्रियाम् इति
घिसंज्ञाश्रितं कार्यं घिसंज्ञकात् परतः टा इत्यस्य स्थाने न इति आदेशः यथा हरिणा इत्यत्र कृतः तद्वत् प्रकृतेऽपि भवत्येव इति भावः। अतः सुसखि टा सुसखि न सुसखिना इति रूपं तृतीयाविभक्तेः एकवचने भवति इति भावः। द्विवचने सुसखिभ्यां सुसखिभिः सखिहरिवत्। चतुर्थी विभक्तेः एकवचने कथयति मूले पश्यन्तु सुसखये इति। एवं किल तत्र सुसखि इति शब्दः चतुर्थी विभक्तिः वर्तते। सुसखि इति शब्दात् परतः ङे इति प्रत्ययः चतुर्थी विभक्तेः एकवचने आगच्छति इति च वयं जानीमः। अतः सुसखि इत्यस्मात् ङे प्रत्यये परतः कथयति व्याख्याता घेर्ङ् इति गुणे अयादेशः। एवं खलु घिसंज्ञा अस्ति एव इति कृत्वा घेर्ङ् इति प्रवर्त्यत्येव। अतः सखि इत्यत्र विद्यमानस्य इकारस्य एकारादेशः अत्र भवत्येव। सम्यक्। अतः सुसखे ए ततः एचोयवा यावः इत्यनेन एकारस्य अयादेशः सुसखय् ए सुसखये इति च रूपं तत्र सिद्धं भवति। समीचीनम्। ततः अग्रे कथयति ङसीति। मूले पश्यन्तु ङसि ङसोः गुणे कृते इदानीम् एवं चतुर्थीविभक्तेः एकवचनं साधितं खलु। द्विवचने सुसखिभ्यां पूर्ववत् सखिहरिवत्। बहुवचने सुसखिभ्यः पूर्ववत् सखिभ्यः इतिवत्। क्लेशो नास्ति। तत्र पञ्चमी एकवचने षष्ठी एकवचने च षष्ठ्याः एकवचने च विशेषं कथयति। पञ्चम्याः एकवचने षष्ठ्याः एकवचने च विशेषं कथयति। कथयति ङसीति। मूले पश्यन्तु ङसि ङसोः गुणे कृते कथयति। एतावतः भागस्य व्याख्यां करोति। ङसि ङसोः ङेन इति गुणे कृते एवं खलु गुणो भवति। ख्यत्यात् इत्युत्पन्नेत्यन्वयः एवं खलु गुणः आदौ भवति। वा न वा गुणः आदौ भवति। तर्हि का स्थितिः जायते सुसखे अस् सुसखे अस् पञ्चम्यां षष्ठ्यां च एवं खलु। कथि ख्यत्याद् इत्युत्पन्न नाम गुणः कृतः यण न जातः यण न जातः इति कृत्वा उत्तमपि कुतः न खलु भवति। कृतयणः एव कृतयणः एव तत्र उत्तमं भवति। सख्युः इत्यादिषु यथा अस्माभिः दृष्टं। प्रकृते तु घिसंज्ञायाः अपायः नास्ति। घिसंज्ञायाः अपायः नास्ति इति कृत्वा तत्र गुणः भवत्येव। यणं प्रबाध्य गुणः भवत्येव। अतः यथा हरेः इति रूपं भवति तद्वत् प्रकृतेः सुसखेः इति रूपं भवति इत्यर्थः। कथयति कुतीत्यत आह ङसिङसोः गुणे कृते कथयति कृतयणादेशत्वाभावादिति नाम उत्पन्न भवति। कुतः न भवति तद् अग्रे उपरि उक्तं खलु। पश्यन्तु मूले कृतयणादेशत्वाभावात् ख्यत्यात् इत्युत्पन्न नाम ख्यत्यात् परस्य इत्यनेन सूत्रेण उत्पन्न भवति इति भावः। एवं खलु। अतः उत्तमं तु प्रकृते न शङ्कनीयम् इति। यतः तत्र यणं प्रबाध्य आदौ गुणः प्रवृत्तः। गुणः च अत्र घिसंज्ञाकारणात् प्रवर्तते। हरेः इत्यादौ यथा तथा। समीचीनम्। तदेव कथयति अग्रे व्याख्याता ख्यत्यादित्यत्र कृतयणादेशनिर्देशेन यत्र यणादेशप्रवृत्तिः तत्रैव उत्पत्प्रवृत्तेरिति भावः। नाम यत्र यण जातः भवति आदौ ततः परमेव तत्र ङसिङसोः अकारस्य उत्वं भवति नान्यथा। तर्हि प्रकृते किं कर्तव्यं। प्रकृते गुणः जातः
सुसखे अस् उभयत्रापि। तदनन्तरं गञ्जिगसोश्च इत्यनेन पूर्वरूपं खलु भवति। अतः हरेः इत्यत्र पठितं सुसखेस्। सुसखेस् इत्यवस्थायां सस्य रुत्तविसर्गे सति सुसखेः इति रूपं सिद्धं भवति इति भावः। समीचीनम्। तर्हि पञ्चमी विभक्तेः द्विवचने किं रूपं? सुसखिभ्यां पूर्ववत्, सुसखिभ्यः पूर्ववत्। षष्ठी विभक्तेः द्विवचने किं रूपं? सुसख्योः। एवं खलु। बहुवचने च सुसखीनाम् इति। मूले कश्चन विशेषः अस्ति वा वचनानः? आम्, सुसखे सुसखौ इत्युच्यते। सप्तमी विभक्तेः एकवचने उच्यते सुसखौ इति। कः विशेषः? तद् व्याख्याता कथयति, ततः अग्रे कथयति, यत्र पङ्क्तिः त्यक्ता आसीत् ततः अग्रे पश्यन्तु। सुसखेरिति ङसिङ्गसोः एतद्रूपं तदुक्तमेव। सुसखौ इति सप्तम्याः एकवचनस्य विषये कथयति। किं कथयति? अच्छघेः इत्यौत्वं। यतोहि इदानीं घिसंज्ञा अस्ति खलु। असखी इति प्रतिषेधः न प्रवर्तते कृत्वा घिसंज्ञा अस्ति इति कृत्वा अच्छघेः इत्यनेन ङी स्थाने औदादेशः, इकारस्य स्थाने च अदादेशः भवत्येव। अतः सख सुसख औ सुसखौ इति रूपं सिद्धं भवति। सम्यक्। यदा तु घिसंज्ञा न भवति तदा तु अस्माभिः तत्र केवल औदादेशे सति, केवले औदादेशे सति, नाम ङी इत्यस्य स्थाने औ, ततः च यणि सति सख्यौ इति रूपं साधितं। परन्तु प्रकृते घिसंज्ञा वर्तते इति कृत्वा अच्छघेः इत्यस्य प्रवृत्तिः भवत्येव। सम्यक्। ततः अग्रे कथयति एवमिति। मूले पश्यन्तु। एवम् अतिशयितः सखा अतिसखा। कथयति सुसखिशब्दवदित्यर्थः। एवं नाम एवमेव, यथा सुसखि इति शब्दः साधितः प्रादिसमासे तद्वत् अतिशयितः अतिशयितः सखा अतिसखा इत्यत्र व्रादिसमासः एव भवति, कोदिप्रादयः। सम्यक्। एवं खलु कथयति अतिसखेति, कथयति प्रादिसमासः, कथयति न पूजने न पूजनात् इति नटच। तदेव अत्रापि राजाः सखिभ्यश्च इत्यनेन तत्र समासान्तः प्राप्तः भवति, परन्तु अत्रापि पूजनार्थः सम्माननार्थः एव अस्ति। नाम एषः अतिशयेन सखा वर्तते इति तावान् सम्मानस्य भावः तस्मिन् वर्तते, अतः पूजा गम्यमाना वर्तते। अतः समासान्तः टच प्रत्ययो न भवति। तर्हि प्रकृतेपि सर्वेपि विचाराः तथैव यथा सुसखी इति शब्दे कृताः। अतः अतिसखा अतिसखायो अतिसखायः, हे अतिसखे हे अतिसखायो हे अतिसखायः इति प्रथम। द्वितीयायाम् अतिसखायम् अतिसखायौ अतिसखीन्, अतिसखिना अतिसखिभ्याम् अतिसखिभिः अतिसखये अतिसखिभ्याम् अतिसखिभ्यः इति चतुर्थी। अतिसखेः अतिसखिभ्याम् अतिसखिभ्यः अतिसखेः अतिसख्योः अतिसखीनाम् इति षष्ठी। अतिसखौ अतिसख्योः अतिसखिषु इति इमानि रूपाणि तत्र सिद्धानि भवन्ति। समीचीनम्। तत्र इदानीम् अग्रे अग्रिमविचारे प्रवेशात् पूर्वं कश्चन उद्ग्रन्थस्थः विषयः उच्यमानः वर्तते। तं विषयं वयं केवलं शृणुमः, यावच्छक्यं बुद्धौ अवतारयामः, यत्नं कुर्मः,
बुद्धौ पूर्णतया न प्रवेक्ष्यति यदि तर्हि क्लेशो नास्ति, चिन्ता नास्ति। एतावान् विषयः यदि अवगतः पर्याप्तः वर्तते। आम्, अग्रे या पङ्क्तिः अस्ति, परमः सखा यस्य इति विग्रहे इत्यादि इत्यतः पठनीयमस्ति। तत्र व्याख्याता तत्रापि अस्मान् नेष्यति, परन्तु ततः पूर्वम् उद्ग्रन्थस्थः विषयः, नाम एतावता तत्र सुसखी अतिसखी इत्यत्र इति शब्दद्वय विषये यावान् विचारः पठितः तत्सम्बद्धम् उद्ग्रन्थस्थ विचारम् आनीय अस्माकं पुरतः स्थापयन् वर्तते। शब्देन्दुशेखरे अर्थात् सिद्धान्तकौमुद्याः व्याख्याग्रन्थः यः भवति तत्र कश्चन विचारः उक्तः वर्तते, कश्चन पक्षः उपस्थापितः वर्तते, तं पक्षमाश्रित्य किञ्चिदत्र कथयन् अस्ति। प्रायशः तत्रत्याः एव पङ्क्तयः भवन्ति, ईषदितस्ततः वर्तते, तावदेव कथयति। वस्तुतस्तु उदाहृते सुसखि अतिसखि शब्दे च, नाम सुसखि शब्दे अतिसखि शब्दे च घिसंज्ञा न भवत्येव, नाम घिसंज्ञा न भवति, न भवत्येव। कुतः? अस्माभिः वस्तुतः घिसंज्ञा प्रतिपादिता वर्तते, यतः असखी इति निषेधः तत्र न प्रवर्तते इति प्रतिपादितम् अस्ति अस्माभिः। दीक्षितमतं पुरस्कृत्य तथा प्रतिपादितम् अस्ति, तथैव अस्माभिः साधितं वर्तते। यावदवगतं तावत् बुद्धौ स्थापयामः। परन्तु अत्र नागेशस्य मतम् अस्ति। नागेशः युक्त्या अत्र कथयन् अस्ति, नाम घिसंज्ञा न भवत्येव। कुतः? तत्र युक्तिः अग्रे वक्ष्यते। कथयति, शेषो घ्यस इत्यत्र हि असखि इति शेषविशेषणम् इति, नाम असखि इति यदुक्तं तद् शेषविशेषणं वर्तते। नाम शेषः इति, शेषश्च कः इति अस्माभिः तत्रैव पठितम्। उक्तात् अन्यः शेषः, तस्य विशेषणं भवति किम्? असखि इति। तदन्तविधिः, तदन्तविधिः तत्र अवगन्तव्यः। ततः सूत्रार्थः कः ज्ञातव्यः इति पश्यन्तु इति कथयति। किं कथयति? सखिशब्दान्तभिन्नः शेषः घिसंज्ञकः इति लभ्यते इति। सखिशब्दान्तभिन्नः शेषः घिसंज्ञकः इति लभ्यते। नाम सखिशब्दान्तः यः शब्दः वर्तते तद्भिन्नः यः शब्दः वर्तते तस्य घिसंज्ञा भवति इति अर्थः लभ्यते। तर्हि भवन्तः चिन्तयेयुः, सखिशब्दस्य तर्हि घिसंज्ञायाः निवारणं कथम् इति चेत् व्यपदेशिवद्भावेन सखिशब्दः सखिशब्दान्तः तत्र ग्राह्यः। एवं खलु? तर्हि तत्र किमुक्तं? कः सूत्रार्थः लब्धः तदन्तविधिद्वारा? तत्र अवधानं कुर्वन्तु। सखिशब्दान्तभिन्नः शेषः, तस्य घिसंज्ञा भवति इत्युच्यते। एवं खलु? अग्रे तत्र कथयति, अत एव यस्येति च, इतः अग्रे अतीव सूक्ष्मः विचारः आरब्धः वर्तते। अतः अत्र यदि अग्रिमप्रकरणेषु पठितानि यानि सूत्राणि तेषां यदि अवगमनम् अथवा सूत्रार्थविचारः किञ्चित् बुद्धौ भवति तदा तत्र स्पष्टता भवितुमर्हति, अन्यथा क्लेशः। तथापि वदामि, भवन्तः च यावच्छक्यं शृण्वन्तु, यत्नं कुर्वन्तु। अन्यथा गच्छता कालेन अग्रिमप्रकरणानां पठनोत्तरम् अत्रत्यानां विचाराणामपि स्पष्टता भविष्यति। परन्तु यथा उक्तमेव पूर्वं, व्याख्यातुः शैली भवति। अस्माकं बुद्धिं तथा प्रौढविचारैः अपि परिचितां कारयन् भवति। सम्यक्। अस्तु, तर्हि अग्रे किं कथयन् अस्ति? एतावता कथं तदन्तविधिं प्रतिपाद्य सूत्रार्थं प्रकटितवान् अस्ति। यद्यपि एवं रीत्या सूत्रार्थः अस्माभिः पूर्वं न पठितः वर्तते, परन्तु शेषविशेषणं भवति असखि इति तत्र नाम
शेषोऽभ्यसकी इत्यत्र असखि इति शेषस्य विशेषणं भवति, अतः अत्र तदन्तविधिः भवति। अतः सखिशब्दान्तभिन्नः शेषः घिसञ्ज्ञकः इति लभ्यते इति एतावदुक्तं वर्तते। अग्रेपि एषः किं प्रतिपादयन्नस्ति इति वयम् अग्रिमे पाठे अत्र द्रक्ष्यामः। अद्यतनपाठे तावत् एतावानेव विचारः अथवा विवरणं पर्याप्तम् इति कृत्वा समयानुरोधेन अत्रैव अयं पाठः उपसंह्रियते, मङ्गलं क्रियते, मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयं पञ्चषष्ठः पाठः अथवा पञ्चषष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।